श्रीसरस्वतीद्वादशनामस्तोत्रम्। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम, द्वितीयं च सरस्वती, तृतीयं शारदा देवी, चतुर्थं हंसवाहना, पञ्चमं जगति ख्यातं, षष्ठं वागीश्वरीं तथा कौमारीं सप्तमं प्रोक्तं, अष्टं ब्रह्मचारिणी, नवमं बुद्धिधात्री च, दशमं वरदायिनी, एकादशं क्षुद्रघण्टा, द्वादशं भुवनेश्वरी। ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरीं तस्य प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम, द्वितीयं च सरस्वती, तृतीयं शारदा देवी, चतुर्थं हंसवाहना, पञ्चमं जगति ख्यातं, षष्ठं वागीश्वरीं तथा कौमारीं सप्तमं प्रोक्तं, अष्टं ब्रह्मचारिणी, नवमं बुद्धिधात्री च, दशमं वरदायिनी, एकादशं क्षुद्रघण्टा, द्वादशं भुवनेश्वरी। ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरीं तस्य प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। सरस्वती त्वयं दृष्ट्या वीणापुस्तकधारिणी हंसवाहसमायुक्ता विद्यादानकरी मम। प्रथमं भारती नाम, द्वितीयं च सरस्वती, तृतीयं शारदा देवी, चतुर्थं हंसवाहना, पञ्चमं जगति ख्यातं, षष्ठं वागीश्वरीं तथा कौमारीं सप्तमं प्रोक्तं, अष्टं ब्रह्मचारिणी, नवमं बुद्धिधात्री च, दशमं वरदायिनी, एकादशं क्षुद्रघण्टा, द्वादशं भुवनेश्वरी। ब्राह्मी द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरीं तस्य प्रसन्ना परमेश्वरी। सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती।